अहं सर्वस्य प्रभव मत्त सर्व प्रवर्तते इति मत्वा भजन्ते मां बुद्धभाव समन्विताः मच्चिता मद्गत प्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थः मोहमज्ञानजमुत्तमः नाशयात्मभावस्त ज्ञानदीपेन भास्वता। अर्जुन उवाच। अहं परं ब्रह्म परमधाम पवित्रं परमं भवान् पुरुषं शाश्वतमदिव्यमादिदेवमजं विभु। आहुस्त्वां ऋषयो सर्वे देवर्षि नारदस्तथा असितो देवलो व्यास स्वयं चैव ब्रवीषि मे। सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्ते हरवेदुर्देवा न दानवा। स्वयमेवात्मनात्मानं वेतत्थं तं पुरुषोत्तम भूतभावेन भूतेश देवदेव जगत्पते। वक्तुमर्हस्यशेषेण दिव्या ह्यात्मविभूतयो याभिर्विभूतिभिर्लोकानिमां त्वं व्याप्य तिष्ठसि। कथं विद्यामहं योगी त्वां सदा परिचिन्तयन् केषु केषु भावेषु चिन्त्योऽसि भगवन् मया। विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृणुत्व नास्ति मेऽमृतम्। श्रीभगवानुवाच। हन्त ते कथयिष्यामि दिव्यात्मविभूतयो प्रधानस्य कुरुश्रेष्ठ नास्यन्त विस्तरस्य मे। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च। आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशिः। वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासव इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना। रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षराक्षसां वसूनां पावकाश्चास्मि मेरुशिखरिणामहं। पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्द सरसामस्मि सागर। महर्षीणां भृगुरहं गिरामस्मैक्यमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालय। अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथ सिद्धानां कपिलो मुनिः। उच्चैःश्रवसमश्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपः। आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्प सर्पाणाम् अस्मि वासुकी। अनन्तश्चास्मि नागानां वरुणं द्वादशामहं पितॄणामर्यमा चास्मि यमसंयमतामहं। प्रह्लाद चास्मि दैत्यानां कालो कालयतामहं मृगाणां च मृगेन्द्रः वैनतेयश्च पक्षिणां पवनं पवतामस्मि रामशस्त्रभृतामहं। झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी स्वर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादप्रवदतामहम्। अक्षराणाम् अकोरस्मि द्वन्द्वसामासिकस्य च अहमेवाव्ययः कालो धाताहं विश्वतो मुखः। मृत्युः सर्वहरश्चाहमुद्भवश्च भविष्यतां कीर्तिश्रीवाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा। बृहत्साम तथा साम्नां गायत्री छन्दसामहम् मासानां मार्गशीर्षः मृत्यूनां कुसुमाकरं द्यूतछलयतामस्मि तेजस्तेजस्विनामहं ज्येयोऽस्मि व्यवसायोऽस्मि। सत्त्वसत्त्वोऽवतावः ऋषीणां वासुदेवश्रीं पाण्डवानां धनञ्जय मुनीनामप्यह व्यास कवीनां कुशनां कविः दण्डदमो युतामस्मि नीतिरस्मि चिकित्सतां मौनं चैवास्मि गुह्यानं ज्ञानं ज्ञानं वदामः यच्चापि सर्वभूतानां बीजतदहमर्जुनः न तदस्ति विना तस्य मया भूता चराचरः नान्तस्ते मम दिव्यानां विभूतीनां परन्तपः एष उद्देशतः प्रगतो विभूते विस्तरयो मया यद्यद् विभूतिमत्तत्त्वं श्रीमदुर्जितमेव वा तदेवावगच्छत्वं मम तेजं असम्भवः अथो वा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृष्ण मे।